श्रीगुरुभ्यो नमः। शङ्कारूपेण मच्चित्तं पङ्कीकृतमभूद्यया किङ्करीयस्य सामाया शङ्कराचार्यमाश्रये। केन्द्रीयसंस्कृतविश्वविद्यालयीय राजीव गांधी परिसरे ऐषमः संस्कृतोत्सवम् उपलक्ष्य स्वरभाषा शास्त्रार्थसभा नाम्नी दिनत्रयव्यापिनी संगोष्ठी आयोजिता वर्तते। अत्र वयं तृतीयाधिवेशने स्मः। अत्र अस्माकं विद्यापीठस्य विद्वांसः स्वीयवाक्यार्थान् प्रस्तुन्वन्ति। तत्र शिक्षाशास्त्रविभागप्राध्यापकाः आचार्याः गौरङ्गभागवर्याः सत्राध्यक्षस्थानं वहन्ति। व्याकरणविभागप्राध्यापकाः अध्यक्षाश्च डॉक्टर चन्द्रशेखरभट्टवर्याः व्याकरणे, वेङ्कटेशताताचार्यवर्याः मीमांसाशास्त्रायां, डॉक्टर श्रीकरविवर्याः साहित्यशास्त्रे, एम रवानन्दभट्टवर्याः ज्योतिषशास्त्रे, अरुणभट्टवर्याः व्याकरणशास्त्रे च स्वीयवाक्यार्थान् प्रस्तुन्वन्ति। तेभ्यः सर्वेभ्योऽपि स्वागतं व्याहरामि। आरम्भे प्रथमतः डॉक्टर चन्द्रशेखरभट्टवर्याः व्याकरणशास्त्रे स्वीयवाक्यार्थं प्रस्तुन्वन्ति। तेभ्यः स्वागतम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्ते जगतः पितरौ वन्दे पार्वतीपरमेश्वरौ। ओं नमः पाणिनिकात्यायनपतञ्जलिभ्यः। अस्यां शास्त्रार्थसभायां न कर्मधारयान् मत्वर्थीयः इति कञ्चन लघुभूतं विषयम् आश्रित्य ईषदुपस्थापयितुम् इच्छामि। ततः पूर्वं व्याकरणस्य प्रशस्तिं किञ्चिदिव उक्त्वा अग्रे गम्यते। साधुशब्दाः प्रयोक्तव्याः इति नियमः। साधुभिर्भाषितव्यं न साधुभिः। साधुशब्दज्ञानञ्च व्याकरणात् भवति। अत एव व्याकरणस्मृतेः प्रामाण्यम् अङ्गीकृतं मीमांसकैरपि। यद्यपि काव्येभ्यः लोकव्यवहाराद्वा यथा कथञ्चित् शब्दज्ञानं भवितुम् अर्हति, व्याकरणशास्त्रेणैव शास्त्रमेव तत्र आश्रयणीयमिति नास्ति। परन्तु अस्माभिः इदमुच्यते ज्ञानपूर्वके प्रयोगे अभ्युदयः तत्तुल्यं वेदशब्देन। शास्त्रज्ञानपूर्वकं यदि शब्दः नाम प्रकृतिप्रत्ययविभागज्ञानपूर्वकं यदि साधुशब्दाः प्रयुज्यन्ते तत्र धर्मोत्पत्तिरस्ति। अयं विशेषः केवलं भाषा नाम भावाभिव्यक्तये इति संस्कृते नास्ति, तदपि अस्ति। कश्चन विशेषः तत्र वर्तते, धर्मजनकत्वं शब्दप्रयोगस्य महर्षिभिः स्थापितम्। अतः
इयं भाषा विशिष्टं स्थानम् आवहति। अन्यथा केवलं भावाभिव्यक्तिरेव प्रयोजनं यदि स्यात् भाषायाः, तर्हि इतरभाषावत् इयमपि भाषा स्वस्वरूपात् प्रच्युता भवेत्। लोके दृश्यन्ते बह्व्यः भाषाः स्वस्य रूपं परिवर्तितं कुर्वन्ति। एवं संस्कृतभाषापि स्यात्, परन्तु कैश्चित् इत्थं पाणिन्यादीन् दूषयन्ति केचन। भाषा संस्कृतभाषा कठिनीकृता पाणिन्यादिभिः उपहासादिकं कुर्वन्तु नाम कामं, परन्तु या एषा भाषा अद्यत्वे उपलभ्यते तस्याः स्वरूपमपि अवलोकयितुं न शक्यते स्म यदि पाणिनिर्न स्यात् अथवा व्याकरणं न स्यात्। तस्मात् अस्ति व्याकरणस्य महत्त्वं। यद्यपि भगवत्पादैरुक्तं न हि रक्षति डुकरीकरणे, परन्तु तस्य अर्थं कैश्चित् अथवा तात्पर्यं कैश्चित् अन्यत्र नीत्वा तदेव वाक्यं केवलं ताम् आनुपूर्वीं वैभवं कुर्वन्ति, आनुपूर्व्याः वैभवं कुर्वन्ति केचित्, परन्तु तत् तात्पर्यम् अवगन्तव्यमित्येव अस्ति। तैरेव भगवत्पादैः भाष्ये बहुत्र यदि विशिष्टः शब्दः याति सूत्रनिर्देशपुरस्सरमेव तैः अग्रे गम्यते। भवतु। व्यवहारकाले केचन प्रयोगाः दृश्यन्ते। नैयायिककुले अयं प्रयोगः अस्ति वा न वा ज्ञायते, मया श्रुतं ततः। तमः अरूपिद्रव्यं, रूपिद्रव्यं न इति तु अस्ति प्रयोगः, तस्य साधुत्वमस्ति। यदि कदाचित् अरूपिद्रव्यम् इति उच्यते तर्हि अस्ति वा साधुत्वम् इति चिन्त्यते। एवं केचन प्रयोगाः फलितकेशी इति प्रचुरतया प्रयुज्यते। सूक्ष्मेक्षिकावन्तः महर्षयः इत्यपि प्रयोगः अवलोक्यते। चारुरूपवत्यः कन्यकाः, मृदुस्वभाववान् एषः, दुरहङ्कारी इत्यादि प्रयोगाः अवलोक्यन्ते। किम् एतेषां शब्दानां शास्त्रानुग्रहः अस्ति वा? अन्ते ज्ञायते। वर्णो वर्णेन इति सूत्रे भाष्ये एतद्विचारं कर्तुं भाष्यकर्ता उपक्रान्तं। तत्रादौ वार्तिकं समानाधिकरणसमास बहुव्रीह्योः परत्वात् बहुव्रीहिः इति किञ्चिद्वार्तिकमस्ति। वार्तिकस्य अयमर्थः, यत्र समानाधिकरणसमासः नाम तत्पुरुषः समानाधिकरणः कर्मधारयः, कर्मधारयसमासः एवं बहुव्रीहिसमासः एकस्मिन्नेव लक्ष्ये उभयोः प्रवृत्तिः यत्र तत्र विप्रतिषेधः याति। विप्रतिषेधो नाम तुल्यबलानां सूत्राणाम् अथवा तुल्यबलयोः द्वयोः सूत्रयोः अन्यत्र चरितार्थयोः एकस्मिन् लक्ष्ये युगपत्प्राप्तिः। तत्र कर्मधारयः अस्ति, बहुव्रीहिश्च अस्ति। बहुव्रीहेः अवकाशः प्रदर्श्यते कण्ठे कालः इत्यत्र। कण्ठे कालः यस्य सः कण्ठे कालः। विधिकरणबहुव्रीहिः, यद्यपि बहुव्रीहिः समानाधिकरणानामेव इति नियमो अस्ति, तथापि सप्तमी विशेषणे बहुव्रीहौ इति सूत्रे, पूर्वनिपातसूत्रे सप्तमीपदग्रहणात् विधिकरणबहुव्रीहिरपि अस्ति इति गम्यते। पद्मनाभः, चक्रपाणिः इत्यादयः विधिकरणबहुव्रीहयः। परन्तु समानाधिकरणस्य इदानीं कर्मधारयस्य अन्यत्र अवकाशः कल्प्यते। वीरः पुरुषः, वीरपुरुषः, अत्र कर्मधारयः समानाधिकरणसमासस्य अवसरः।
कण्ठे कालः यस्य सः कण्ठे कालः इत्यत्र बहुव्रीहेरवसरः। वीरः पुरुषः यस्मिन् इत्यर्थः यदा विवक्षितः तदा समानाधिकरणसमासस्यापि प्राप्तिः बहुव्रीहेरपि अपि प्राप्तिः। तत्र परत्वात् बहुव्रीहिर्भवति विप्रतिषेधेन इति उक्तम्। एवञ्च वीरपुरुषको ग्रामः, बहुव्रीहिः यदा भवति वीरपुरुषो ग्रामः इत्यपि प्रयोगः अस्ति। तस्मिन् प्रयोगे सन्देहः जायते, किं कर्मधारयः आहोस्वित् बहुव्रीहिः इति। समासान्ते यः कप्रत्ययः अस्ति सः विकल्पेन भवति। वीरपुरुषको ग्रामः इत्युक्ते असन्दिग्धं बहुव्रीहिः इति गम्यते। वीरपुरुषः इत्युक्ते तु अन्यपदार्थं शब्दान्तरप्रयोगे सत्येव ज्ञायते, नान्यथा। तत्र सन्देहः जायते, अतः तत्र परत्वात् बहुव्रीहिः इति व्यवस्थाप्यते। परन्तु तत्र वार्तिकस्य शेषभूतं किञ्चित् वचनमस्ति, वाक्यशेषः कदाचित् कर्मधारयः सर्वधनाद्यर्थः इति। कदाचित् कर्मधारयो, कदाचित् क्वचित् इत्यर्थे, क्वचित् कर्मधारयो भवति। एवं बहुव्रीहि कर्मधारयोः उभयोः प्राप्तयोः परत्वात् बहुव्रीहिः इति सत्यं, क्वचित् कर्मधारयो भवति इति वक्तव्यं सर्वधनी इत्यादि रूपसिद्ध्यर्थं। केचन प्रयोगाः वर्तन्ते मया आदौ उपस्थापिताः लोके इदानीम् उपलभ्यमानाः प्रयोगाः, परन्तु भाष्ये उपस्थापिताः केचन प्रयोगाः सर्वधनी, सर्वबीजी, सर्वकेशी नटः, गौरखरवदरण्यं, कृष्णसर्पवान् वल्मीकः, गौरमृगवदरण्यं, लोहितशालिमान् ग्रामः इत्यादिशब्दाः तत्र उक्ताः। यदि तत्र बहुव्रीहिः इति स्वीक्रियते तेषां प्रयोगाणां सिद्धिर्न भवति। कुतः? सर्वधनी, सर्वाणि धनानि यस्य सः इति वक्तव्यं बहुव्रीहिपक्षे, सर्वधनः इति भवति तदा। यदा तु कर्मधारयः स्वीक्रियते सर्वाणि धनानि सर्वधनानि, सर्वधनानि अस्य सन्ति इत्यर्थे सर्वधनी, सर्वधनी, सर्वकेशी इत्यादिशब्दाः खलु अत्र इदानीं व्युत्पादनीयाः। कर्मधारयः स्वीक्रियते चेदेव सर्वधनी इत्यादीनां शब्दानां व्युत्पत्तिः कृता भवति। बहुव्रीहिः यदि आश्रियते तर्हि बहुव्रीहिणैव मत्वर्थीयस्य उक्तत्वात् पुनः मत्वर्थीयप्रत्ययः न स्यात्, उक्तार्थानाम् अप्रयोगः इति न्यायात्। तस्मादत्र क्वचित् कर्मधारयः भवति इति वक्तव्यम्। भवतु अत्र बहुव्रीहिः इति चेत् पूर्वोक्तरीत्या बहुव्रीहिणा एव मत्वर्थीयप्रत्यये कृते यो अर्थः गम्यते सः अर्थः उक्तः। यतोहि बहुव्रीहिविधौ मत्वर्थे बहुव्रीहिः इत्यपि उक्तम्। कृष्णसर्पवान् वल्मीकः, कृष्णः सर्पः यस्मिन् सः कृष्णसर्पो वल्मीकः इति खलु भाव्यं बहुव्रीहिः क्रियते चेत्। सर्वाणि धनानि यस्य सः सर्वधनः इति खलु वक्तव्यं। परन्तु सर्वधनी इत्यादि प्रयोगः तदा कर्तुं न शक्यते। अतः कर्मधारय आश्रयणीयः इति। इदानीं पृच्छ्यते बहुव्रीहिर्भवति चेत् बहुव्रीहिणा उक्तार्थत्वात् पुनः मत्वर्थीयप्रत्ययो न भवति। कर्मधारेणापि उच्यते खलु मत्वर्थः उक्तः, तस्मात् कर्मधारये सत्यपि मत्वर्थस्य उक्तत्वात् पुनः मत्वर्थीयप्रत्ययेन न भाव्यं। विप्रतिषेधः कृतः अत्र तुल्यबलवत्वात्। परन्तु तुल्यबलं कथमित्युक्ते उभयत्रापि दोषः अस्ति। कर्मधारयस्वीकारेपि मत्वर्थः उक्तः, बहुव्रीहिस्वीकारेपि मत्वर्थः उक्तः इति कृत्वा इदानीं पूर्वोक्तरीत्या आश्रयणीया, परत्वात् बहुव्रीहिः इत्येव वक्तव्यम्। अत्र विप्रतिषेधः आश्रयितुं न शक्यते। विप्रतिषेधम् आश्रिय मत्वर्थीयो भवति इत्येव वक्तव्यं। बहुव्रीहिर्भवति इत्येव वक्तव्यं, मत्वर्थीयप्रत्ययः न भवति। परन्तु अत्र विप्रतिषेधाश्रयणं दोषाय। कथम् इति चेत्
तुल्यबलविरोधे परङ्कार्यम् इति उच्यते। तुल्यबलवत्वम् अत्र उपपादयितुं न शक्यते। कुतः इति चेत् कर्मधारयः अन्तरङ्गः भवति विचार्यमाणे। सर्वाणि धनानि सर्वधनानि स्वपदार्थमात्रे कर्मधारयः विधीयते। स्वपदार्थेन सह अन्यपदार्थे बहुव्रीहिर्विधीयते। तस्मात् स्वपदार्थे विधीयमानस्य कर्मधारयस्य अन्तरङ्गत्वम् बहुव्रीहेः बहिरङ्गत्वम् अन्तरङ्गबहिरङ्गयोः विप्रतिषेधः न घटते। तस्मात् समानं बलं तयोः नास्ति। तस्मात् कर्मधारे एव कर्तव्यः एतादृशस्थले। एवं तर्हि सर्वत्र कर्मधारे एव प्राप्नोति। यत्र बहुव्रीहिः कर्तव्यः तत्र सर्वत्रापि कर्मधारे एव प्राप्नोति। सर्वात्मना मत्वर्थीयप्रत्ययं कृत्वैव प्रयोगः कर्तव्यः। वीरपुरुषवान् ग्रामः इत्येव वक्तव्यं भवति। वीरपुरुषो ग्रामः इति वक्तुं न शक्यते इति आपतति। एवं तर्हि विप्रतिषेधः अत्र न आश्रीयते। समानाधिकरणसमासबहुव्रीह्योः बहुव्रीहिर्भवति विप्रतिषेधेन इत्येतत् इष्टिः। इष्टिः नाम महाभाष्यस्य अतैव महत्त्वमस्ति इष्टिमत्वात्। इष्टिः इच्छति भाष्यकारः। इष्टतः तत्र व्यवस्था भवति, इष्टानुरोधेन व्यवस्था भवति। एवं स्वातन्त्र्यं भाष्यकारस्य अस्ति। इष्टतो व्यवस्था इति चेत् वीरपुरुषः इत्यादौ आदावेव अन्यपदार्थः विवक्षणीयः। वीरः पुरुषः यस्मिन् सः वीरपुरुषको ग्रामः इति। यदि बहुव्रीह्यर्थः विवक्ष्यते तर्हि बहुव्रीहिसमासः भवति। बहुव्रीहिणा उक्तत्वादेव मत्वर्थीयः न भवति इति उच्यते। किञ्च उक्तम् अनुक्तम् इत्येतदेव विप्रतिषेधनियामकं व्यवस्थानियामकं न भवति। कर्मधारयसंज्ञा बहुव्रीहिसंज्ञा अस्ति इत्यतः अनभिधानव्यवस्था इति न। तत् स्वाभाविकी अभिधानव्यवस्था स्वाभाविकी भवति। अतः अत्र विप्रतिषेधः वक्तुं न शक्यते। इष्टिः स्वीकर्तव्या इति। यदि इष्टतः व्यवस्था भवति तर्हि इदं वचनं नावश्यकं, न्यायतः एव सिद्ध्यति। यतोहि सर्वत्र लाघवमिष्यते। सर्वेपि लाघवमेव वाञ्छन्ति। एकेन मासेन भाष्यकारैः दृष्टान्तः प्रदर्श्यते। एकेन मासेन मासशतं माससहस्रं प्राप्तुमिच्छति ऋषीबलः। एकं मासम् उक्त्वा ततः शताधिकान् मासान् सङ्गृह्णाति खलु। एवमेव एकेन कुद्दालकेन कारीसहस्रं धान्यं सङ्गृह्णाति। कुद्दालकखननसाधनम्। एकेन कुद्दालकेन कारीसहस्रं धान्यं लभते सः। एवमेव इहापि मत्वर्थीयप्रत्ययं कृत्वा कर्मधारयात् मत्वर्थीयप्रत्ययं कृत्वा बहुव्रीहि प्रयोगकरणापेक्षया बहुव्रीह्याश्रयणमेव वरं। कुतः? कर्मधारयात् मत्वर्थकरणे स्वपदार्थे कर्मधारया आदौ वक्तव्यः। तस्य मत्वर्थीयप्रत्ययं प्रति गुणीभूतत्वं वक्तव्यम् इत्येवं प्रतिपत्तिगौरवमस्ति। बहुव्रीहौ तु आदावेव अन्यपदार्थो विवक्ष्यते इत्यतः वृत्तिद्वयकल्पना नास्ति। तत्र शाब्दं लाघवमपि अस्ति। कर्मधारयप्रकृतिकमत्वर्थीयप्रत्ययान्तात्तु प्रत्ययान्तस्य प्रयोगे तु वृत्तिद्वयं कल्प्यं। समासवृत्तिः अनन्तरं तद्धितवृत्तिः इत्येवं वृत्तिद्वयं कल्प्यं। बहुव्रीहौ तु एकया एव वृत्त्या इष्टः अर्थः सिद्ध्यति इत्यतः बहुव्रीहौ लाघवम्। तस्मात् यत्र उभयोः प्राप्तिरस्ति, एवं प्रसङ्गः अस्ति, तत्र बहुव्रीहिरेव प्रयोक्तव्यः इति लोकतः अयं सिद्धः नियमः। एवमेव व्यवस्था न कर्मधारयान् मत्वर्थीयः बहुव्रीहिश्चेत् तदर्थप्रतिपत्तिकरः इति शास्त्रसिद्धं वचनमिदं वार्तिकं न अथवा सूत्रं न। तद् न्यायसिद्धम् इदं वचनं। तत्र बहुव्रीहिरेव आश्रयणीयः। तर्हि इदानीं प्रश्नः उदेति,
सर्वधनी इत्यादीनां प्रयोगः, सर्वधनी, सर्वकेशी, सर्वबीजी इत्यादि प्रयोगाः कथं सम्पाद्याः इति चेत् अत इनिठनौ इति एकं सूत्रं। तत्र इनिप्रत्ययः विधीयते। इनिप्रकरणे सर्वादेश्च इति पठ्यते। सर्वादिः यः शब्दः अस्ति तस्मात् इनिप्रत्ययो भवति इति। सर्वधनी, सर्वबीजी, सर्वकेशी इति सर्वेपि शब्दाः सर्वादयः, सर्वशब्दः आदौ वर्तते, आद्यवयवः। तत्र सर्वत्रापि इनिप्रत्ययः क्रियते, नाम कर्मधारयं कृत्वा। मत्वर्थी अयं नियमो नास्ति, परन्तु सर्वधनशब्दः इनिप्रकरणे पठितः इत्यतः इनिप्रत्ययो भवति सर्वधनी, सर्वकेशी नटः इत्यादि प्रयोगाः इदानीं सिद्धाः। एवमपि कृष्णसर्पवान् वल्मीकः, गौरखरवदरण्यं, लोहितशालिमान् ग्रामः इत्यादि प्रयोगाः न सेत्स्यन्ति खलु। तेषां तत्र पाठो नास्ति। इनिप्रकरणे सर्वादेश्च इति पठितं, तावतापि एतेषां सङ्ग्रहो न जातः। कृष्णसर्पवान् वल्मीकः इति अत्र समाधीयते। कृष्णश्चासु सर्पश्च इति उच्यते आदौ कृष्णसर्पः। यद्यपि कृष्णसर्प इति जातिविशेषः, कृष्णः कृष्णवर्णः सर्पः इति न। कृष्णश्चासु सर्पस्य इति विग्रहस्तु क्रियते न्यायव्युत्पादनाय, परन्तु तत्र विग्रहो न सम्भवति। कृष्णवर्णः न सः इति नियमो नास्ति, जातिविशेषः। तस्मात् तत्र बहुव्रीहिः यद्याश्रियते, कृष्णः सर्पः यस्मिन् वल्मीके सः कृष्णसर्पवान् इति, सः कृष्णसर्पः इति बहुव्रीह्या जातिप्रतीतिः न भवति, जातिप्रत्ययो न भवति। तस्मात् अत्र बहुव्रीहिः आश्रयितुं न शक्यते इत्यतः अत्र कर्मधारे एव आश्रयणीयः अगत्या। वृत्तिद्वयप्रयुक्तगौरवमत्र सोढव्यं। कर्मधारयं कृत्वा मत्वर्थेन जातिः अभिसम्बध्यते। तस्मात् कृष्णसर्पवान् वल्मीकः, गौरखरवदम्, एते सर्वेपि शब्दाः मत्वर्थीयः अत्र जातिप्रकृतिकात्। गौरखरः इत्यपि जातिविशेषः। गौरमृगवदरण्यं, लोहितशालिमान् ग्रामः, अत्रापि अयं जातिशब्दः इति कृत्वा मत्वर्थीयः भवति। तर्हि एतावता किमायातम्? न कर्मधारयान् मत्वर्थीयः इति तु अस्त्येव नियमः। तर्हि प्राक् प्रदर्शिताः केचन प्रयोगाः लोके विश्रुताः, अस्मदादिभिः क्रियमाणाः, तेषां का गतिः इति चेत् तेषां यद्यपि असाधुत्वमेव। अरूपिद्रव्यं तत्र न कर्मधारयात् इत्युक्तं। कर्मधारयशब्दः तत्पुरुषस्य उपलक्षणम्। अतः तत्पुरुषसमासं कृत्वा मत्वर्थीयप्रत्ययकरणापेक्षया बहुव्रीहिः यदि तत्र समर्थः भवति तर्हि बहुव्रीहिरेव कर्तव्यः। अतः अरूपम् इत्यनेन सिद्ध्यति खलु, तमः अरूपं द्रव्यं। परन्तु पूर्वोक्तरीत्या रूपमस्य अस्ति इति रूपी न रूपि अरूपि इति तु भवति, परन्तु तादृशप्रसङ्गेपि बहुव्रीहिरेव कर्तव्यः इति अनेन नियमेन ज्ञायते। अरूपं द्रव्यम् इत्येव वक्तव्यम् इति। यद्यपि अयं नियमः व्यभिचरितः इति कथयन्ति केचन, असुब्वतः इति कश्चन प्रयोगः भाष्यकाराणां वर्तते। असुब्वतः न सुप् असुप्, सः अस्य अस्ति इति असुब्वत्, असुब्वतः तस्य असुब्वतः इति। अत्रापि तत्पुरुष आदौ नैतत्पुरुषः, ततः मत्वर्थे प्रत्ययः अस्ति खलु, तस्मात् सः नियमः न सार्वत्रिकः, अनित्योऽयं नियमः इति यद्याश्रीयते। परन्तु भाष्यकार्यप्रयोगं ज्ञापकत्वेन आश्रित्य अस्य अनित्यत्वकल्पनापेक्षया सिद्धा या व्यवस्था अस्ति सा एव आश्रयणीया। तस्मात् अस्मदादयः अवश्यम् एतादृशप्रयोगं कुर्वाणाः प्रत्यवयन्ति इति उक्त्वा विरम्यते।
न कर्मधारयान् मत्वर्थीयः बहुव्रीश्चेत्तदर्थप्रतिपत्तिकरः इति नियमम् आश्रित्य भाष्यप्रयोगाः कथं सिद्ध्यन्ति इति हृद्यं व्याख्यानं प्रदत्तवन्तः चन्द्रशेखरभट्टवर्याः तेभ्यः धन्यवादाः। अधुना मीमांसाशास्त्रे डॉक्टर ताताचार्यवर्याः स्वीयव्याख्यानं प्रस्तुवन्ति, तेभ्यः स्वागतम्। दिशन्तु मे देव सदा त्वदीया दया तरङ्गानुचराः कटाक्षाः श्रोत्रेषु पुंसाममृतं क्षरन्तीं सरस्वतीं संश्रितकामधेनुम्। मान्याः सभायाम् उपस्थिताः अन्तर्जालमाध्यमेन पश्यन्तश्च विद्वांसः, सर्वेषामपि शास्त्राणां मूलभूतस्य वेदस्य प्रामाण्यं मीमांसकैः कथं स्थाप्यते इत्यस्मिन् विषये विचारः प्रस्तूयते। सर्वाणि हि शास्त्राणि व्याकरणादीनि वेदस्य अङ्गत्वेन तदर्थविचाररूपेण तदर्थज्ञानसाधनत्वेन प्रवृत्तानि। तादृशस्य मूलभूतस्य वेदस्य प्रामाण्येनैव हि सर्वेषां शास्त्राणां स्थितिः सम्भवति इत्यतः अयम् अत्यन्तं प्रधानविषयो भवति, वेदस्य प्रामाण्यम् इति। तत्र शाबरभाष्ये चोदनालक्षणोऽर्थो धर्मः इत्यस्मिन् सूत्रे धर्मे चोदनायाः विधिवाक्यस्य प्रामाण्यं प्रतिज्ञातम् इति उक्त्वा तत्प्रामाण्यविषये शङ्का कृता। नन्वतथा भूतमप्यर्थं ब्रूयाच्चोदना यथा यत्किञ्चन लौकिकं वचनं नद्यास्तीरे पञ्चफलानि सन्ति इति। तत्तथ्यमपि भवति वितथमपि भवति। शब्दः इत्युक्ते प्रमाणमेव भवति इति वक्तुं न शक्यते। लौकिकं वाक्यं कश्चन एवं प्रयुङ्क्ते नद्यास्तीरे पञ्चफलानि सन्ति इति, सः आप्तश्चेत्, प्रयोक्ता पुरुषः आप्तश्चेत् तदुक्तं वाक्यं प्रमाणं भवेत्, अथवा तद्वाक्यं विप्रलम्भनार्थं प्रयुक्तम् इत्यपि स्यात्। अतः तद्वदिदमपि वाक्यमेव, इदमपि तथ्यमपि भवेत् वितथमपि भवेत्, कथं वेदवाक्यं चोदना प्रमाणमेव इति उच्यते इति। तत्र एवं प्रश्नः कृतः व्याख्यातृभिः कुमारिलभट्टैः श्लोकवार्तिके, कथं लौकिकवचनदृष्टान्तेन नित्यनिर्दोषचोदनायाः अप्रामाण्यम् आशङ्क्यते। लौकिकं हि वचनं केनचित् पुरुषेण प्रणीतं, तस्य पुरुषस्य विप्रलिप्सा भवति अथवा भ्रमः भवेत्, तदानीं तेन प्रणीतं वाक्यम् अप्रमाणं भवेत्। परन्तु तादृशी शङ्का अत्र नित्ये वेदे नास्त्येव, यतः शब्दे तावत् दोषाधीनः वक्त्रधीनः दोषः वक्त्रधीनः भवति। यदा वक्ता एव वेदस्य, नित्यस्य वेदस्य नास्ति, कश्चन प्रणेता नास्ति, तर्हि कथम् एतादृशदोषः अत्र आशङ्क्यते, वैतथ्यं कथम् अत्र शङ्क्यते इति प्रश्नः कृतः। तत्र उक्तं वेदस्य रचयिता पुरुषः भवतु मा वा उभयथापि तत्र अप्रामाण्यं भवेदेव इति। किञ्च
आप्तप्रणीतत्वं प्रामाण्ये हेतुः भवति। अत्र नित्यत्वं चेत् आप्तप्रणीतत्वं नास्ति इत्येव आगतं। तथा च प्रामाण्यहेतोः एव अभावात् आप्तप्रणीतत्वस्य अभावात् सुतराम् अप्रमाणत्वं भवति इति। किं वेदस्य ईश्वरप्रणीतत्वं मीमांसकाः न स्वीकुर्वन्ति वा इत्युक्ते ईश्वरप्रणीतत्वं न स्वीकुर्वन्ति। कुतः? ईश्वरप्रणीतत्वं वेदे न सम्भवति। यतः अर्थं बुद्ध्वा शब्दरचना इति न्यायः अस्ति। अग्निहोत्रं जुहुयात् स्वर्गकामः इति वाक्यमस्ति। तस्य वाक्यस्य अर्थं बुद्ध्वा ईश्वरेण इदं वाक्यं रचितम् इत्येवं वक्तव्यम्। एतद्वाक्यार्थे प्रमाणं किम् अन्यद् भवितुमर्हति? प्रत्यक्षादिविषयः अयं न भवति। स्वर्गयागयोः साध्यसाधनभावः प्रत्यक्षादिप्रमाणगोचरो न भवति। तस्मात् अन्येन प्रमाणेन ज्ञात्वा इदम् उपदिष्टम् इति वक्तुमेव न शक्यते। तर्हि केन प्रमाणेन इदं ज्ञातम् इति अन्ततो गत्वा पृष्ठे वेदादेव ज्ञातम् इति वक्तव्यं। तर्हि वेदोपि ईश्वरोपि वेदादेव ज्ञात्वा उपदिशति इत्येव वक्तव्यं भवति इत्यतः ईश्वरः प्रतिकल्पं वेदं स्मृत्वा उपदिशति इत्येतावदेव अङ्गीक्रियते, न तु ईश्वरः वेदं प्रणीतवान् इति स्वीक्रियते। न योगिनां तु ज्ञानम् अतीन्द्रियेऽपि अर्थे यथा प्रत्यक्षं भवति तद्वत् ईश्वरस्य एतादृशार्थविषयकज्ञानं भवितुं नार्हति वा प्रत्यक्षादिप्रमाणान्तरेण इति पृष्टे अयं यः अतिशयः दृश्यते सः योग्ये एव अर्थे। यथा केशाः कस्यचित् एकः केशः कस्यचित् पार्श्वस्थस्यैव दृश्यते, दूरस्थस्यापि केशः दृश्यते। तत्र अतिशयिता तस्य इन्द्रिये अतिशयः वर्तते चेत् एवमेव योगिनामपि तत्तत्प्रमाणयोग्ये एव अर्थे प्रत्यक्षं जायते, प्रत्यक्षादिकम् उत्पद्यते इति स्वीक्रियते। न तु रसनेन्द्रियेण रूपं गृह्यते इत्येवम् उच्यते। अतः तादृश अतिशयविशिष्टेन इन्द्रियेण प्रत्यक्षरूपेणैव सर्वमपि ज्ञानं प्राप्नोति ईश्वरो वा योगी वा इत्येवं स्वीकृत्य तेन प्रणीतः वेदः इत्यपि न स्वीक्रियते। तर्हि इदानीं किम् आगतम्? ईश्वरप्रणीतत्वं वेदे अङ्गीक्रियते चेदपि तत्र प्रामाण्यं तावता नागच्छति। ईश्वरः आप्तः इति उच्यते चेदपि ईश्वरेण कथम् इदं ज्ञातम् इति पृष्टे वेदादेव ज्ञातम् इति यदि नोच्येत तर्हि वेदस्य प्रामाण्यं पुनः नागच्छति। तस्मात् ईश्वरप्रणीतत्वाङ्गीकारेण प्रयोजनं नास्ति। वेदस्य नित्यत्वमेव भवति चेदेव प्रामाण्यं भवति इति। परन्तु इदानीं वेदस्य आप्तप्रणीतत्वं न स्वीकृतं चेत् नास्तिकैः कानिचन अनुमानानि उच्यन्ते अप्रामाण्यसाधने। स्वर्गयागादिसम्बन्धविषया चोदना मृषा प्रत्यक्षाद्यगतार्थत्वात् ईदृग्बुद्धादिवाक्यवत् इति। अत्र स्वर्गयागादिसम्बन्धविषया चोदना इत्युक्ते स्वर्गकामो यजेत इत्यादिवाक्यं पक्षः। मृषा अप्रामाण्यम् अत्र साध्यम्। तत्र हेतुः प्रत्यक्षाद्यगतार्थत्वम् इति। प्रत्यक्षाद्यगतार्थत्वात् इति प्रमाणान्तर अगोचरविषयकत्वात्। शब्देन यः आप्तेन प्रणीतः शब्दः प्रमाणं भवति, स च शब्दः प्रमाणान्तरेण प्रतिपन्ने अर्थे प्रवृत्तः। अतः प्रमाणान्तर अवगतार्थविषयकः सः शब्दः अस्ति। अत्र तु प्रमाणान्तरावगतार्थविषयकत्वं नास्ति। स्वर्गयागादिसम्बन्धविषया चोदना या अस्ति सा प्रमाणान्तरावगतार्थविषयिका नास्ति। तस्मात् प्रत्यक्षादिप्रमाणान्तरागतार्थत्वात्
तत्र मृषात्वं साध्यते, अप्रमाणत्वं साध्यते। तत्र दृष्टान्तः ईदृग्बुद्धादिवाक्यवत्। इदानीम् ईदृग्बुद्धादिवाक्यवत् इत्युक्ते चैत्यवन्दनादिबोधकं यत् बुद्धादिवाक्यमस्ति तादृशवाक्यस्य अप्रामाण्ये दृष्टान्तत्वेन ग्रहणं कृतम्। इदानीम् अयं प्रयोगः एव कस्य अस्ति? बौद्धादीनां स्यात्। ये वेदस्य प्रामाण्यं नाङ्गीकुर्वन्ति तेषामेव अयं प्रयोगः। तत्रैव ईदृग्बुद्धादिवाक्यवत् इत्येवं दृष्टान्तः कथं स्यात्? यतः दृष्टान्तः उभयवादिसम्मतः भवेत्, अन्ततो गत्वा यः वादी अस्ति तस्य वा सम्मतो भवेत्। बौद्धादिरेव स्वयम् ईदृग्बुद्धादिवाक्यवत् इत्येवं कथम् उदाहर्तुं शक्नोति इति प्रश्नः स्यात्। तत्र एवं वक्तव्यम्, अयं प्रयोगः कस्यचित् अन्यस्य नास्तिकस्य, जैनस्य वा अन्यस्य वा भवेत्, यः वेदस्य प्रामाण्यं न स्वीकरोति। यदा बौद्धः प्रयुङ्क्ते ईदृग्जैनादिवाक्यवत् इत्येवं सः ब्रूयात्। इत्येवं परस्परं तेषां वाक्यानां दृष्टान्तत्वं भवितुमर्हति इति। अनन्तरं द्वितीयम् अनुमानप्रयोगं दर्शयति। यद्वाप्तेनाप्रणीतत्वात् बालोन्मत्तादिवाक्यवत् इति। यद्वा आप्तेन अप्रणीतत्वात् तत्र दृष्टान्तः बालोन्मत्तादिवाक्यवत् इति। साध्यं तदेव, पक्षोऽपि स एव, स्वर्गयागादिसम्बन्धविषया चोदना इति यः पक्षः पूर्वमुक्तः स एव। आप्तेन तत्र अप्रमाणम् इत्येव साध्यनिर्देशः। आप्तेन अप्रणीतत्वात् इति हेतुः भवति। इत्युक्ते आप्ताप्रणीतत्वमेव अत्र अप्रामाण्ये हेतुः इति। तत्र दृष्टान्तः बालोन्मत्तादिवाक्यवत् इति। बालोन्मत्तादिवाक्ये तावत् आप्ताप्रणीतत्वमस्ति, अप्रामाण्यमपि अस्ति। तद्वदेव वेदस्यापि नित्यत्वपक्षे आप्ताप्रणीतत्वात् अप्रामाण्यम् इत्येवम् अप्रामाण्यं साध्यते। तृतीयः प्रयोगः व्योमादिवच्च नित्यत्वात् प्रामाण्यस्य निराकृतिः इति। पुनः स एव पक्षः, स्वर्गयागादिसम्बन्धविषया चोदना अप्रमाणं। कुतः? नित्यत्वादिति हेतुः। दृष्टान्तः व्योमवत् इति। व्योम्नि नित्यत्वमस्ति, अप्रामाण्यमस्ति। तद्वदेव अत्रापि नित्यत्वात् अप्रामाण्यं साध्यते इति। अनन्तरम् अन्यः प्रयोगः, यदि वा पुरुषाधीनप्रामाण्याः सर्वचोदनाः। यदि वा पुरुषाधीनप्रामाण्याः सर्वचोदनाः वाक्यत्वात् पुरुषोक्तिवत् इति। अत्र पुरुषाधीनप्रामाण्यं साध्यते इत्युक्ते वक्तृभूतपुरुषगतप्रामाण्यानुविधायि प्रामाण्यकत्वं साध्यते इति। इत्युक्ते तत्र प्रामाण्यमस्ति चेत् अत्रापि प्रामाण्यं स्यात्। इत्युक्ते वक्तुः पुरुषस्य प्रामाण्ये सति तत्प्रणीतस्य वाक्यस्य प्रामाण्यं भवेत्। तस्य प्रामाण्याभावे अस्यापि प्रामाण्यं, वाक्यस्य तत्प्रणीतवाक्यस्यापि प्रामाण्यं न स्यात् इति। इत्युक्ते वक्तृभूतपुरुषप्रामाण्या अन्वयव्यतिरेकानुविधायि प्रामाण्यकत्वं साध्यम् इति भवति। तर्हि वक्ता पुरुषः एव यदा वेदे नास्ति तर्हि तद्गतप्रामाण्यम् इत्यपि नास्ति। तर्हि तदभावात् अत्रापि प्रामाण्याभावः एव सिद्धो भवति इति भावः। तत्र वाक्यत्वं हेतुः। आप्तवाक्यम् अनाप्तवाक्यं वा दृष्टान्तः स्वीकर्तुं शक्यते। तत्र आप्तवाक्ये कीदृशं प्रामाण्यमस्ति? वक्तृभूतपुरुषप्रामाण्यान्वयानुविधायि अस्ति तत्प्रामाण्यं। वाक्यत्वरूपहेतुरपि अस्ति। अतः एवं रूपेण अनेनापि अनुमानेन वेदस्य अप्रामाण्यमेव सिद्ध्यति इति आगच्छति।
अनन्तरम् एतावता किं जातम् एवं स्थिते तु वेदस्य सति वा नरे सति वा असति वा नरे प्रामाण्यं दुर्लभं मत्वा नन्वित्येतदचूचुदत् नित्यनिर्दोषचोदनायाः कथम् अप्रामाण्यम् आशङ्क्यते इत्युक्ते तदानीमेव अप्रामाण्यसाधनं सौकर्येण कर्तुं शक्यते सुतराम् अप्रमाणत्वं वक्तृप्रामाण्यवर्जनात् इति यतः वक्तृगतप्रामाण्येन किल शब्दस्य प्रामाण्यं वक्ता एव नास्ति इत्युक्ते प्रामाण्यहेतुभूतवक्तृप्रामाण्यं नास्ति इत्यतः वाक्यप्रामाण्यहेतुभूतवक्तृप्रामाण्यं नास्ति इत्यतः सुतराम् अप्रमाणत्वं सिद्ध्यति अतः ननु इत्येवं नन्व तथा भूतमप्यर्थं ब्रूयात् चोदना इत्येवं शङ्का सुतराम् उपपद्यते इत्येवं तस्याः शङ्कायाः उपपादनं कृतम्। एतदनन्तरं प्रामाण्यं तावत् वक्तृधीनं नास्ति स्वतः एव प्रामाण्यम् इति स्वतः प्रामाण्यसाधनार्थं घट्टः आगतः। तत्र स्वतः प्रामाण्यम् इत्युक्ते तत् कथं साधितम् इत्युक्ते सर्वेषामपि ज्ञानानां प्रामाण्यं स्वतः ज्ञायते इति स्वीकुर्मः। स्वतः ज्ञायते इत्युक्ते तत्र प्रामाण्यम् इत्येव कः पदार्थः इति वक्तव्यं। सामान्यतः तद्वति तत्प्रकारकत्वम् इति उच्यते चेत् अत्र तत् सङ्गतं न भवति। कुतः येन कारणेन ज्ञानं प्रमाणम् इति व्यवह्रियते तत् प्रामाण्यम् इति स्वीकुर्मः। इत्युक्ते अर्थस्य तथात्वम् इत्यर्थः। अर्थस्य तथात्वे ज्ञानं प्रमाणम् इति व्यवह्रियते तस्मात् अर्थतथात्वमेव ज्ञानप्रामाण्यम् इति। घटे घटत्वम् अस्ति चेत् अर्थस्य तथात्वं घटः घटत्वेन ज्ञातः तर्हि अर्थस्य घटस्य तथात्वं घटत्वत्वमेव प्रामाण्यम्। अर्थतथात्वम् इत्युक्ते अर्थे विद्यते इति प्रतीयते तदेव ज्ञानस्य प्रामाण्यम् इति व्यवह्रियते। तस्मादेव उच्यते ज्ञानस्य प्रामाण्यं स्वतः ज्ञायते इत्युक्ते तदर्थम् अन्यस्य ज्ञानस्य अनुव्यवसायस्य वा संवादस्य वा अपेक्षा न भवति इति। यदि सत्यं रजतम् इदं रजतम् इत्येवं रजतत्वेन ज्ञातं तज्ज्ञानं तस्य ज्ञानस्य प्रामाण्यं यदि न ज्ञातं तर्हि प्रवृत्तिः न सिद्ध्यति। कुतः अत्र रजतत्वं तेन तत्र प्रामाण्यं न ज्ञातम् इत्युक्ते कः अभिप्रायः अर्थस्य तथात्वं न ज्ञातम् इति। यतः अर्थस्य तथात्वमेव प्रामाण्यम् इति उक्तं चेत् प्रामाण्यं न ज्ञातम् इत्युक्ते अर्थस्य तथात्वं न ज्ञातं। रजतस्य अस्य पूर्ववर्तिनः पदार्थस्य रजतत्वं न ज्ञातं चेत् प्रवृत्तिरेव न भवेत्, प्रवृत्तिस्तावत् भवति। अतः ज्ञानम् अर्थं निश्चाययति इत्यस्यैव ज्ञानं स्वतः प्रमाणम् इति व्यवहारः। ज्ञानम् अर्थं तथात्वेन निश्चाययति इत्येतावता एव ज्ञानं प्रमाणम् इति व्यवह्रियते, ज्ञानस्य स्वतः प्रामाण्यम् इति। तथा च इमान्यपि वाक्यानि स्वर्गकामो यजेत इत्यादीन्यपि वाक्यानि अर्थं बोधयन्ति। स्वर्गयागयोः साध्यसाधनभावसम्बन्धम् अवगमयन्ति। तर्हि यागादेः स्वर्गसाधनत्वं स्वर्गादिफलसाधनत्वं बोधयन्ति इत्युक्ते तत्र यदि किमपि बाधकं न भवति तर्हि इदं ज्ञानं प्रमाणम् इत्येव। यदि ज्ञानकाले एव स्वर्गकामो यजेत इति वाक्यात् यदा बोधः जायते तदा एव यागात् स्वर्गः भवति न वा इत्येवं संशयात्मकं ज्ञानं यदि जायेत तर्हि वक्तुं शक्यते इदं प्रमाणं नास्ति इति। यतः अर्थस्य तथात्वं न निश्चाययति किल एतादृशं ज्ञानं संशयात्मकं ज्ञानं। तस्मात् इदं ज्ञानम् अप्रमाणं स्वतः प्रमाणं नास्ति इति वक्तुं शक्यते। तथा तु नास्ति। भ्रमात्मकज्ञानमपि तथैव करोति किल। शुक्तौ यदा इदं रजतम् इति ज्ञानं जायते तदानीमपि अर्थस्य तथात्वं निश्चीयते किल। इत्युक्ते अर्थस्य पूर्ववर्तिनः पदार्थस्य रजतत्वत्वम् अनेन ज्ञानेन निश्चीयते इति।
परन्तु कालान्तरे तज्ज्ञानं बाधितं भवति किल, तदनन्तरं तस्य अर्थतथात्वनिश्चायकत्वं न भवति इत्यतः स्वतः प्राप्तं प्रामाण्यं बाधज्ञानेन अपोद्यते इति उच्यते। अतः बाधज्ञानाभावे स्वतः प्राप्तं प्रामाण्यं तथैव तिष्ठति। वैदिकवाक्यजन्यस्य ज्ञानस्य कालान्तरे पुरुषान्तरे अवस्थान्तरे देशान्तरे वा बाधः नास्ति। कुतः? अग्निहोत्रात् स्वर्गः भवति इति उच्यते, इदानीमेव जायते वा इत्युक्ते वाक्येन किम् इदानीमेव जायते इति उक्तं वा? नोक्तम्। अतः वाक्येन यदुक्तं तत् सत्यं न इत्यपि वक्तुं न शक्यते किल। तस्मात् सत्यम् इति वक्तुं किमपि नापेक्षितम्। इदं ज्ञानं प्रमाणम् इति वक्तुं किमपि अन्यत् नापेक्षितं, स्वतः प्रमाणं भवति। अप्रामाण्यम् अपवादरूपेण यदि लब्धं तदानीं पूर्वावगतं प्रामाण्यम् अपोदितं भवति। अतः एतस्य प्राप्तस्य प्रामाण्यस्य अपवादः बाधेन न भवति चेत् पूर्वावगतं प्रामाण्यं तथैव तिष्ठति। तस्मात् अग्निहोत्रस्वर्गादिसम्बन्धविषयिणी या चोदना अस्ति सा प्रमाणम् इति। पूर्वं ये अनुमानप्रयोगाः उक्ताः तत्र प्रयोगाणां तु सर्वेषां वक्ष्यामः प्रतिसाधनम् इत्येवं रूपेण सप्रतिसाधनं वक्ष्यते इति उक्तम्। तत्र किं सप्रतिसाधनम् इत्युक्ते प्रत्यनुमानम् एवं भवति, चोदनाजनिता बुद्धिः प्रमाणं दोषवर्जितैः कारणैर्जन्यमानत्वात् लिङ्गाप्तोक्त्यक्षबुद्धिवत् इति। चोदनाजन्यं ज्ञानं प्रमाणं दोषवर्जितैः कारणैः जन्यमानत्वात् इति। यदा तावत् एतस्य वक्ता पुरुषः एव नास्ति इत्युक्तं, वचसः दोषस्तावत् पुरुषाधीनः, पुरुषद्वारा एव दोषस्य अनुप्रवेशः भवति, पुरुष एव वक्ता नास्ति इत्युक्तं, तर्हि दोषः नास्ति। अतः दोषरहितैः कारणैः जन्यमानत्वात् चोदनाजन्या बुद्धिः प्रमाणम्। तत्र दृष्टान्तः लिङ्गाप्तोक्त्यक्षबुद्धिवत्। लिङ्गजन्या बुद्धिः सद्धेतुजन्यं ज्ञानम् एवं प्रत्यक्षजन्यं ज्ञानं यथा प्रमाणं भवति तथा इदमपि इति। एवं अनाप्तेन अप्रणीतत्वात् इत्यपि अन्यः हेतुः। अनाप्तेन अप्रणीतत्वात् चोदनाजन्या बुद्धिः प्रमाणम् इति। परन्तु अनाप्तेन अप्रणीतत्वम् इति साधनीयं किल, अयं हेतुरेव साधनीयः किल इत्युक्ते, अनाप्तेन अप्रणीतत्वसिद्धिः अपौरुषेयत्वसिद्ध्या भविष्यति। तस्य च निरूपणम् एतस्यैव पादस्य प्रथमपादस्य अन्ते पृथगधिकरणेन कृतमस्ति। एवं रूपेण वेदस्य प्रामाण्यं तस्य नित्यत्वाङ्गीकारे एव सिद्ध्यति इति मीमांसकानाम् आशयः इत्येतावदुक्त्वा विरमामि। धन्यवादाः। वेदस्य प्रामाण्यं स्वतः एव सिद्ध्यति, न तु अन्यप्रामाण्याधीनं तत्कृतप्रामाण्यम् इति सुष्ठु प्रतिपादितवन्तः वेङ्कटेशताताचार्यवर्याः तेभ्यः धन्यवादाः समर्प्यन्ते। अग्रे साहित्यविभागप्राध्यापकाः डाक्टर् शेखरवर्याः स्वीयवाक्यार्थं प्रस्तुवन्ति। तेभ्यः स्वागतम्। श्री गुरुभ्यो नमः। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। सर्वान् गुरुजनान् दर्शकान् च नमस्कृत्य इदानीं व्यञ्जनाविरोधिनां मतखण्डनम् इति विषये किञ्चित् वक्तुम् इच्छामि। तत्र के व्यञ्जनविरोधिनः
इति जिज्ञासायाम् अलङ्कारशास्त्रपरम्परायां केचन आचार्याः वर्तन्ते। महिमाभट्टः, कुन्तकः, धनिकः इत्यादयः केचन आचार्याः व्यञ्जनावृत्तेः विरोधिनः वर्तन्ते। तेषां मतम् आदौ उपस्थाप्य तस्य खण्डनम् अनन्तरं सिद्धान्तपक्षे अहं कर्तुमिच्छामि। सर्वादौ तत्र भट्टलोल्लटस्य मतमस्ति, सोऽयम् ईशोरिव दीर्घतरो अभिधाव्यापारः इति भट्टलोल्लटादीनां व्यञ्जनविरोधिनां मतमस्ति। अस्य अर्थः एवं भवति, बलवता वीरेण तत्र एकेनैव एकः इषुः एकेनैव वेगाख्येन व्यापारेण रिपोः वर्मच्छेदं मर्मभेदं प्राणहरणञ्च विदत्ते, तथैव सुकविप्रयुक्तः एकः एव शब्दः तत्र अभिधाख्यव्यापारेण वाच्यार्थं लक्ष्यार्थं व्यङ्ग्यार्थञ्च बोधयति अथवा बोधयतु इति। अलं वृत्त्यन्तरकल्पनया व्यञ्जनया बोध्यस्य अर्थस्य वाच्यत्वमस्तु इति तात्पर्यमस्ति। द्वितीयः अस्ति, पूर्वपक्षे द्वितीयमतमस्ति, धनिकस्य मतमस्ति। धनिकः दशरूपककर्ता वर्तते, सः निरूपयति, तात्पर्य अव्यतिरेकेण व्यञ्जकत्वस्य न ध्वनिः, यावत् कार्यप्रसारितत्वात् तात्पर्यं न तुलाघृतं। यथा कश्चन घृतस्य विक्रेता वर्तते, धनं स्वीकृत्य घृतस्य विक्रयणं करोति, यावत् धनं दत्तं तावत् घृतं ददाति, तद्वत् तात्पर्यवृत्तिः नास्ति इत्यर्थः। इयम् अभिनवा वृत्तिः व्यञ्जनावृत्तिः या वर्तते, सा व्यञ्जनावृत्तिः तात्पर्यवृत्त्यन्तर्गतत्वात् तात्पर्यवृत्तिबोध्यः एव व्यङ्ग्यार्थः इति धनिकस्य मतमस्ति। इत्युक्ते तत्र तात्पर्यवृत्तेः सीमा न निर्धारितो वर्तते, येन तत्र तात्पर्यवृत्त्या लक्ष्यार्थः व्यङ्ग्यार्थस्यापि ज्ञानं भवति इति तात्पर्यमस्ति। पुनः अग्रिममतमस्ति, यत्परः शब्दः स शब्दार्थः इति। इत्युक्ते यम् अर्थमुद्दिश्य यः शब्दः प्रयुज्यते सः अर्थः तस्य शब्दस्य व्यङ्ग्यार्थः इति। इत्युक्ते यत्र कुत्रापि वा व्यङ्ग्यार्थः भवतु, सः व्यङ्ग्यार्थः यस्मात् मूलशब्दात् निःसृतः वर्तते, सः मूलशब्दः तस्य व्यङ्ग्यार्थस्य अभिधायकः भवति इति। इत्युक्ते तत्र व्यञ्जनावृत्तेः आवश्यकता एव नास्ति, अभिधाव्यापारेण एव व्यङ्ग्यार्थस्य ज्ञानं भवति इति मतमस्ति। इदानीं सिद्धान्तपक्षे सर्वादौ कविराजविश्वनाथस्य मतम् उपस्थापयामि। तत्र सः कविराजविश्वनाथः एवं लिखति यत् वृत्तीनां विश्रान्तेरभिधा तात्पर्यलक्षणाख्यानाम् अंगीकार्या तुर्या वृत्तिर्बोधे रसादिनाम्। इत्युक्ते रसस्य ज्ञानं केवल व्यञ्जनवृत्तिना एव भवति, न अन्येन। तत्र अभिधा इत्युक्ते का इति आदौ पश्यामः। तत्र संकेतितार्थबोधनाद् अग्रिमा अभिधा इति। अभिधा इति व्यापारः केवलं संकेतितार्थमेव बोधयति इति तात्पर्यमस्ति। तत्र मम्मटाचार्यस्य मतमस्ति, साक्षात् संकेतितम् अर्थं यो अभिधत्ते सः वाचकः इति मम्मटाचार्यस्य मतमस्ति। पंडितराज जगन्नाथः तु एवं वदति, तत्र शक्त्याख्यः अर्थस्य शब्दगतः शब्दस्य अर्थगतः सम्बन्धविशेषः एव अभिधा इति। इत्युक्ते शब्दार्थयोः मध्ये बोध्यबोधकभाव सम्बन्धः भवति इति तत्र जगन्नाथस्य मतमस्ति। तर्हि अभिधाव्यापारः कथं कार्यं करोति इत्युक्ते घटः इति पदस्य कम्बुग्रीवादिमान् घटः इति एतावदेव उक्त्वा अथवा निरूप्य विरमति अभिधाव्यापारः। तत्र
संकेतितार्थ बोधन विरतायाः अभिधायाः न वस्तु अलङ्कार रसादि बोधने क्षमत्वम् इत्युक्ते तत्र अभिधा व्यापारेण वस्तु अलङ्कार रसादीनां ज्ञानं न भवति इत्यर्थः। रसादयः तु संकेतिताः न वर्तन्ते इत्यतः तत्र अभिधावृत्त्या रसस्य ज्ञानं न भवति इति। तत्र एवमपि शास्त्रेषु दर्शयन्ति, तत्र ब्राह्मणा पुत्रस्ते जातः कन्याते गर्भिणी इत्यादि वाक्येषु तत्र यः हर्षशोकादयः भावाः भवन्ति ते कदापि अभिधा व्यापारेण न ज्ञायन्ते। तदर्थं व्यञ्जनावृत्तिः अथवा अनुमानप्रमाणेन एव ते भावाः ज्ञायन्ते इत्यतः तत्र अभिधावृत्त्या व्यङ्ग्यार्थस्य ज्ञानं न भवति इति। पुनः तत्र तात्पर्याख्या वृत्तिः तत्र अभिहितान्वयवादिभिः अङ्गीक्रियते। इत्युक्ते एकैकपदार्थबोधानन्तरं विरतायाम् अभिधायां पदार्थानां वाक्यार्थरूपः अन्वयः तात्पर्यवृत्त्या बोध्यते इति तेषां मतमस्ति। परन्तु इयं तात्पर्यवृत्तिः केवलं संसर्गं बोधयित्वा एव विरमति इति सिद्धान्तः वर्तते। इत्युक्ते द्वितीयकक्षागतः यः अर्थः भवति, कक्षायाम् अभिधेयार्थः भवति, द्वितीयकक्षायां तत्र तात्पर्यार्थः भवति, तृतीयकक्षायां लक्ष्यार्थः भवति, चतुर्थकक्षायां व्यङ्ग्यार्थः भवति। अतः द्वितीयकक्षागतः तात्पर्यार्थः अभिधावृत्त्या न ज्ञायते चेत् चतुर्थकक्षायां विद्यमानस्य व्यङ्ग्यार्थस्य ज्ञानं कथम् अभिधावृत्त्या भवति इति सिद्धान्तः। तत्र कश्चन न्यायः अपि वर्तते, तत्र शब्दबुद्धिकर्मणां विरम्य व्यापाराभावः इति। अभिधा किं करोति, एकवारं संकेतितार्थं बोधयित्वा विरमति चेत् पुनः तस्य उत्थानम् असम्भवम् अस्ति इत्यतः पुनः अभिधावृत्त्या अथवा तात्पर्यवृत्त्या वा तत्र व्यङ्ग्यार्थज्ञानं न भवति। यदि तात्पर्यवृत्त्या व्यङ्ग्यार्थज्ञानं भवति इति अङ्गीकुर्मः चेत् लक्ष्यार्थज्ञानाय किमर्थं लक्षणव्यापारः स्वीकरणीयः? तदपि वदन्तु तात्पर्यवृत्त्या एव लक्ष्यार्थज्ञानमपि भवति इति। परन्तु सर्वेपि लक्षणावृत्तिं तु स्वीकुर्वन्ति एव। अतः तात्पर्यवृत्त्या तत्र व्यङ्ग्यार्थज्ञानं न भवति इति अर्थः अस्ति। तत्र पूर्वपक्षिणः एवं वदन्ति, अस्तु अभिधाव्यापारेण व्यङ्ग्यार्थज्ञानं मास्तु, तात्पर्यवृत्त्यापि व्यङ्ग्यार्थज्ञानं मास्तु, परन्तु लक्षणाव्यापारेण व्यङ्ग्यार्थज्ञानं भवतु इति यदि वदन्ति चेत् तत्र उच्यते, तत्र मुख्यार्थवादे तद्योगे रूढितोत प्रयोजनात् अन्यार्थो लक्ष्यते यत्सा लक्षणा आरोपिता क्रिया इति। लक्षणाव्यापारः तत्र भवति यत्र मुख्यार्थबाधः भवति तत्रैव भवति। उदाहरणार्थं गङ्गायां घोषः इति वाक्यमस्ति। तत्र गङ्गाशब्दस्य सङ्केतः प्रवाहे एव वर्तते। घोषः इत्युक्ते आबीरपल्ली इति। तेन गङ्गाप्रवाहे आबीरपल्ली इति अर्थः आगमिष्यति। एतेन तत्र मुख्यार्थबाधः वर्तते। प्रवाहे घोषः न भवति इत्यतः गङ्गातीरे घोषः इति, तीरे इति यः अर्थः वर्तते सः लक्ष्यार्थः वर्तते। अतः अत्र एवं वक्तुं प्रयोजनमेवमस्ति, शीतलत्वं पावनत्वम् इति यत् प्रयोजनम् उद्दिश्य कविः एवं प्रयुक्तवान् इति उच्यते। तर्हि व्यञ्जनया लक्षणाव्यापारेण व्यङ्ग्यार्थज्ञानं भवतु इति वदन्ति चेत् तत्र मुख्यार्थबाधस्थले एव लक्षणाव्यापारः भवति। परन्तु व्यङ्ग्यार्थः एवं नास्ति, मुख्यार्थबाधरहितस्थलेपि व्यङ्ग्यार्थः भवति। तत्र अर्थशक्तिमूलध्वनिस्थले मुख्यार्थबाधः न भवति, तथापि तत्र व्यङ्ग्यार्थः स्वीक्रियते इत्यतः
तत्र अतः लक्षणावृत्तौ व्यञ्जनायाः अन्तर्भावः भवितुं नार्हति इति। मुख्यार्थबाधे तद्योगे इति अस्ति। मुख्यार्थेन सम्बन्धयुक्तः अर्थः एव तत्र लक्षणवृत्त्या ज्ञायते, परन्तु इदानीं व्यङ्ग्यार्थः एवं न भवति। कदाचित् व्यङ्ग्यार्थः मुख्यार्थेन नियतसम्बन्धयुक्तः भवति, कदाचित् व्यङ्ग्यार्थः मुख्यार्थेन साकम् अनियतसम्बन्धयुक्तः भवति, कदाचित् परम्परया सम्बन्धयुक्तः भवति इत्यतः तत्र मुख्यार्थेन साकं तत्र मुख्यार्थयोगे एव लक्षणा भवति, परन्तु व्यञ्जनस्थले मुख्यार्थेन सम्बन्धयुक्तः एव भवति व्यङ्ग्यार्थः इति वक्तुं न शक्यते। कदाचित् चेष्टादिभिः अपि व्यङ्ग्यार्थः ज्ञायते इत्यतः तत्र एवं लक्षणायां व्यञ्जनायाः अन्तर्भावः न भवति। पुनः अभिधा अनन्तरं लक्षण द्वे अपि कथं कार्यं कुरुतः इत्युक्ते तत्र पूर्वसिद्धम् अर्थमेव बोधयति अभिधा। गङ्गायां घोषः इत्यत्र गङ्गाशब्दस्य सङ्केतः प्रवाहे इति अस्ति खलु, अतः प्रवाहरूप अर्थः यः वर्तते सः पूर्वसिद्धः वर्तते। पुनः गङ्गातटे घोषः इति यः अर्थः आगच्छति सोऽपि अर्थः पूर्वसिद्धः वर्तते, परन्तु व्यञ्जनया यः अर्थः प्राप्यते सः अर्थः पूर्वसिद्धः नास्ति। केनापि प्रमाणेन व्यङ्ग्यार्थः पूर्वसिद्धः इति वक्तुं न शक्यते इत्यतः तत्र लक्षणावृत्तौ व्यञ्जनायाः अन्तर्भावः न भवति। पुनः तत्र यद् गङ्गायां घोषः इत्यत्र शीतलत्व पावनत्व इति यत् प्रयोजनमस्ति तत् प्रयोजनमपि लक्षणाव्यापारेण तस्य बोधः भवतु इत्युक्ते तदपि न सम्भवति। किमर्थम् इत्युक्ते तत्र मूलक्षयकारिणी अनवस्था इति दोषः सम्भवति इत्यतः तद् प्रयोजनं लक्षणाव्यापारेण वक्तुं न शक्यते इति। पुनः इतोपि वाच्यार्थव्यङ्ग्यार्थयोः मध्ये अनेके भेदाः वर्तन्ते। तत्र आदौ बोद्धृस्वरूपसंख्या निमित्तकार्य प्रतीतिकालानाम् आश्रयविषयात् भेदः भवति। व्यङ्ग्यार्थः विधिरूपः भवति इत्यतः वाच्यव्यङ्ग्ययोः मध्ये स्वरूपभेदः वर्तते। पुनः तत्र संख्याभेदः गतोस्तमर्कः इति वाक्येन ज्ञायते। सूर्यः अस्तमेति इति वाच्यार्थः एकः एव, परन्तु व्यङ्ग्यार्थस्तु बहवः भवितुम् अर्हन्ति। सन्ध्यावन्दनं कुरु अथवा गां बधाना अथवा कान्तम् अभिसर इत्यादि अनेके व्यङ्ग्यार्थाः भवितुम् अर्हन्ति इत्यतः तत्र वाच्यार्थव्यङ्ग्यार्थयोः मध्ये भेदः वर्तते। पुनः निमित्तभेदः इत्युक्ते शब्दोच्चारणमात्रेण वाच्यार्थः ज्ञायते, परन्तु अत्र व्यङ्ग्यार्थज्ञानाय प्रतिभानैर्मल्यम् अपेक्षते व्यक्तौ इत्यतः तत्र निमित्तभेदः वर्तते। कार्यभेदः इत्युक्ते तत्र वाच्यार्थे केवलं तत्र ज्ञानमात्रमेव भवति, परन्तु व्यङ्ग्यार्थे चमत्कारः अस्ति इत्यतः कार्यभेदः अपि अस्ति वाच्यार्थव्यङ्ग्यार्थयोः मध्ये। पुनः कालभेदः वर्तते। कालभेदः एवमस्ति, वाच्यार्थः आदौ ज्ञायते पश्चात् व्यङ्ग्यार्थज्ञानं भवति इत्यतः वाच्यार्थव्यङ्ग्यार्थयोः मध्ये कालभेदः अपि वर्तते। पुनः आश्रयभेदः अपि वर्तते। वाच्यार्थः सर्वदा शब्दमाश्रित्य तिष्ठति, व्यङ्ग्यार्थः एवं नास्ति। पद तदेकदेश वर्ण रचना इत्युक्ते सङ्घटनम् आश्रित्य तिष्ठति इत्यतः वाच्यार्थव्यङ्ग्यार्थयोः मध्ये भेदः वर्तते। पुनः विषयभेदः, कस्य वा रोषो न भवति इति उदाहरणेन ज्ञायते यत् तत्र सखिमुद्दिश्य वाच्यार्थः वर्तते, पतिमुद्दिश्य व्यङ्ग्यार्थः वर्तते इत्यतः वाच्यार्थव्यङ्ग्यार्थयोः मध्ये विषयभेदः अपि वर्तते। अतः सिद्धान्तरूपेण एवं वक्तुं शक्यते
वक्तुं शक्यते यत् तत्र व्यङ्ग्यार्थः केवलं व्यञ्जनाव्यापारेण एव ज्ञायते, न तु लक्षणव्यापारेण, अभिधाव्यापारेण अथवा तात्पर्यवृत्त्या वा व्यङ्ग्यार्थः न ज्ञायते। केवलं व्यञ्जनाव्यापारे, अतः काचित् तुर्या वृत्तिः अङ्गीकरणीया एव, सा वृत्तिः व्यञ्जना एव इत्युक्त्वा विरमामि। साहित्यशास्त्रोक्तरीत्या व्यञ्जनावृत्तिः अवश्यं स्वीकरणीया। व्यङ्ग्यार्थस्य बोधः अभिधया वा तात्पर्येण वा लक्षणया वा भवितुं नार्हति इति सुष्ठु प्रतिपादितवन्तः डाक्टर् श्रीकरवर्याः, तेभ्यः धन्यवादाः। 5 निमेषानन्तरम् इदं सत्रं पुनः अनुवर्तते।